नमः सर्वेभ्यः। अस्माकं योगनिष्ठजीवनम् इति वर्गे भवतां सर्वेषां स्वागतम्। अत्र इत्युक्ते अत्र वक्तुमिच्छामि, वयं योगनिष्ठजीवनम् इत्यस्य विषये प्रति सप्ताहे किञ्चित् अधिकं पठामः। तर्हि प्रथमतया अत्र योगशास्त्रम् इति यदस्ति तत्र आदौ अस्तित्वं नाम किम् इति ऑन्टोलॉजी इत्यस्मिन् विषये चर्चा भवति। कुतः इदं जगत् किम् अस्ति, कुतः इदं जगत् आगतं, तत्तु कास्मालजी अस्ति। अनन्तरं कथं वयं किमपि जानीमः, कथं ज्ञानं भवति, तत्तु एपिस्टेमोलॉजी अस्ति। एतत् सर्वं वयं विस्तारेण वयं पठामः। यत् सर्वं वयं पठामः तत् सर्वं बहु मुख्यं वर्तते, लाभदायकमपि वर्तते। परन्तु अन्ततो गत्वा अस्माभिः किं करणीयम् इति चेत् साधना एव करणीया। अस्माकं जन्म अस्मिन् जगति किमर्थम् अभवत् इति चेत् परमात्मनः साक्षात्कारार्थम्। अतः यत्किमपि वयं पठामः, कियदपि सत्यं भवतु नाम, परन्तु तथापि तत् केवलं वर्णः अस्ति अथवा वर्णसमुदायः अस्ति। तादृशवर्णसमुदायस्य पठनेन केवलं साक्षात्कारः, परमात्मनः अनन्तसत्तायाः साक्षात्कारः न भवितुम् अर्हति। तत्तु साक्षात्कारः तु केवलं साधनाद्वारा एव भवति। अतः यत्किमपि वयं कुर्मः तत्र किम् अस्ति, केन्द्रे किम् अस्ति इति चेत् साधना एव केन्द्रे वर्तते। यत् वयं मिलित्वा पठामः, चर्चां कुर्मः, एतद् किमर्थं कुर्मः इति चेत् तत्र मार्गः कः, सम्यक् मार्गः, उचितः मार्गः कः, अस्माभिः कथम् आचरणीयम् इति एतत् सर्वं ज्ञातुमेव वयं पठामः। इत्युक्ते आसनानि, कानि आसनानि अस्माभिः आचरणीयानि, अस्माकं भोजनं कथं भवेत्, उपवासः अस्माभिः कथम् आचरणीयः, व्यायामः कथं करणीयः इति एवं रीत्या यद्यद् वयं यस्य विषये वयं ज्ञातवन्तः तत्सर्वं तत्र साधनाङ्गानि इति वक्तुं शक्नुमः। एतानि सर्वाणि साधनायाः सहायकभूतानि सन्ति। तर्हि साधना एव एकमात्र सुन्दरतमं कार्यम् अस्ति यद् वयम् अस्माकं जीवने कर्तुं शक्नुमः। अन्यत् सर्वं यत्किमपि वयं कुर्मः तत्सर्वं केवलं साधनायाः अग्रे सरणार्थमेव, अग्रे वर्धनार्थमेव। यतोहि अत्र अनुचितं वातावरणं यदा भवति अस्माकं शरीरस्य, तदानीं शरीरं सम्यक् न भवति, मनः अपि सम्यक् न भवति। तादृश अवस्थायां साधना तु असम्भवा वर्तते। तस्य साधनायाः सम्भवः एव न भवति। यदा अस्माकम् उचितं वातावरणं भवति, मानसिकवातावरणं, शारीरिकवातावरणं, बाह्यजगति यत् भौतिकवातावरणं, तर्हि यत् सर्वं सम्यक् अस्ति चेत् तदानीं तानि सर्वाणि साधनायाः सहायकभूतानि भवन्ति। तदानीं साधना बहु सुन्दरः अनुभवः अपि भवति। तादृशसन्दर्भे अस्माभिः यदा साधनां कुर्मः तदानीम् आनन्दस्य अनुभवः अवश्यं भवति। तर्हि आनन्दः एव साधना इत्युक्ते किं, साधना इत्युक्ते का इति चेत् आनन्दः एव। तादृश आनन्दस्य प्राप्तिः साधनाद्वारा भवति। यदा आनन्दः भवति साधनाद्वारा तदानीं वयम् अवगन्तुं शक्नुमः, अस्माकम् आकर्षणं वर्तते, परमात्मानं प्रति आकर्षणं वर्तते, अस्माकम् अस्तित्वं केवलं परमपुरुषस्य कृते एव अस्ति। एतत् सर्वं साधनाद्वारा एव भवति। केवलं यत्किमपि वयं पठामः, शृण्मः, सम्यक् अस्ति, मम श्रवणे सर्वं, मम श्रुतिपथे सर्वम् आयाति, सर्वं सम्यक् अस्ति, मह्यं बहु रोचते, एतत् सर्वम् अस्तु नाम, परन्तु वास्तविकतया आनन्दस्य अनुभवः कदा भवति इति चेत् यदा साधना क्रियते। इत्युक्ते परमपुरुषः इति एका सत्ता एव वर्तते, यस्य कृते मम अस्तित्वम् अस्ति इति तादृश अनुभवः साधनाद्वारा एव भवति।
साधनाद्वारा एव परमात्मानं प्रति आकर्षणं वर्धते, नो चेत् न वर्धते। इत्युक्ते भक्तेः वर्धनं कथं भवति इति चेत् साधनाद्वारा एव भवति। यदा अधिकं साधनं कर्तुम् इच्छा भवति अस्माकं, तदानीं वयम् अवगन्तुं शक्नुमः अस्माकम् आकर्षणं परमात्मानं प्रति आकर्षणं वर्धमानम् अस्ति इति वयं ज्ञातुं शक्नुमः। तस्मात् एव आनन्दः अपि लभ्यते। साधना तत्र स्वार्थी व्यवहारः नास्ति। साधना केवलं मम कृते आनन्दम् अपेक्षितम् इति कृत्वा अहं साधनां करोमि इति चेत् तथा नास्ति। वास्तविकतया स्वस्य अस्तित्वस्य विस्मरणं भवति साधनायां। स्वस्य यः अहंभावः अस्ति तस्मात् परं वयं गच्छामः। तत्र किं तत्र परमपुरुषः इति या सत्ता वर्तते तां प्रति अस्माकम् आकर्षणम् अतीव तीव्ररीत्या आकर्षणं वर्धते। तदानीं किं भवति इति चेत् अस्माकं एतादृशभावना भवति यद् अहं परमपुरुषात् पृथक् नास्मि, परमपुरुषः भिन्नः अहं भिन्नः इति न, अहं ब्रह्म अस्मि इति वास्तविक अनुभवः भवति। अहं परमात्मानं इत्युक्ते परमात्मा भिन्नसत्ता, अहं भिन्नसत्ता इति न भवति। तत्र ऐक्यं भवति। अस्माकं यः भावः अस्ति अपि च परमात्मा अनयोः ऐक्यं भवति। इत्युक्ते वास्तविकतया मनः एव न भवति। तदेव आनन्दः इति वयं वदामः। वास्तविक आनन्दः स एव आनन्दः अस्ति। अतः यत्किमपि वयं कुर्मः तत्तु साधनायाः वर्धनार्थं, तादृश अनुभवं प्राप्तुमेव। तादृश अनुभवः सुखात् परम् अस्ति, सुखात् परम् अस्ति। तत्र लौकिकसुखं यद् लभ्यते वस्तुभ्यः तादृशसुखं नास्ति। अनन्तं सुखम् आनन्दम् इत्युक्ते अनन्तं सुखम् इत्युक्ते अनन्तम् अस्ति, तस्य अन्तः नास्ति। यस्य सुखस्य अन्तः भवति तत्तु आनन्दः नास्ति। यद् सुखम् अस्माकं कृते आयाति वस्तुभ्यः अथवा विषयेभ्यः तस्य तु अन्तः अस्ति। इदानीं सुखं भवति, अनन्तरं दुःखं भवति, पुनः सुखं भवति, पुनः दुःखं भवति, तस्य अन्तः अस्ति। यद् सुखं मह्यं लभ्यते कस्माचित् वस्तुभ्यः, कस्माचित् वस्तुतः, तस्य तु नैरन्तर्यं नास्ति खलु। इदानीं लभ्यते, अनन्तरं गच्छति, पुनः अन्यवस्तु अस्ति, तस्मात् सुखं लभ्यते, पुनः गच्छति, पुनः दुःखमायाति। परन्तु आनन्दः तथा नास्ति। आनन्दे नैरन्तर्यं वर्तते। इत्युक्ते सर्वदा तत्र आनन्दस्य भावः, सर्वदा सुखं भवति। इत्युक्ते क्षणिकं नास्ति, सर्वदा सुखम्। अहं सर्वदा सुखी अस्मि इति यः भावः भवति सः तु साधनाद्वारा एव भवति। तादृशी भावना लौकिकसुखात् भिन्नम् अस्ति, लौकिकसुखात् परम् अस्ति। तादृश आनन्दः सर्वेषां मानवस्य कृते अस्ति इत्युक्ते अस्माकं सर्वेषां सामर्थ्यमस्ति तादृश आनन्दं प्राप्तुं। तस्य कृते किम् अपेक्षितम् इति चेत् मानवशरीरम् अपेक्षितम्, अपि च मानवस्य मनः अपेक्षितमस्ति। द्वयमस्ति चेत् पर्याप्तं। तर्हि ताभ्याम् आनन्दस्य अनुभवः भवितुम् अर्हति। अहं सन्यासी अस्मि, अहं गृहस्थः अस्मि इति तेन न कोऽपि सम्बन्धः अस्ति। इत्युक्ते भौतिकजगतः त्यागः अपेक्षितः इति नास्ति। अस्माकं लक्ष्यं किम्? आत्ममोक्षः, अपि च तत्र सेवा, जगतः हितम् इति एव अस्माकं लक्ष्यमस्ति। अस्माकं धर्मः कः इत्यपि वयं जानीमः, मानवस्य धर्मः कः इति जानीमः। अनन्तेषणा एव मानवम् अन्येभ्यः पशुभ्यः पृथक् करोति। अतः अहं सन्यासी अस्मि वा न वा, गृहस्थः अस्मि वा न वा इति तेन सह न कोऽपि सम्बन्धः। अतः कोऽपि कस्यापि एतादृशभावना न स्यात्। इत्युक्ते हीनभावना न स्यात्, हीनमान्यता न स्यात्। अहं तस्मात् न्यूनः अस्मि अथवा न्यूना अस्मि इति तादृशी भावना कदापि न स्यात्। अस्माकं सर्वेषां कृते अपि अयं विषयः उपस्थितः अस्ति। तत्र मानवधर्मः सर्वेषां कृते अस्ति। इत्युक्ते केवलं
अन्यस्य कृते अस्ति, मम कृते नास्ति, अहम् अस्मिन् जन्मनि एतत् सर्वं कर्तुं न शक्नोमि इति तादृशभावना अस्माकं मनसि कदापि न भवेत्। अस्माकं सर्वेषामपि सामर्थ्यं वर्तते साधनां कर्तुं। तस्य कृते किम् अपेक्षितम् इति चेत् केवलं मनः, शरीरं तदेव अपेक्षितमस्ति। तर्हि इदानीं प्रश्नः भवति, किमर्थं वयं तत्र करपत्राणि पठामः? केवलं साधना एव करणीया चेत् किमर्थं करपत्राणि पठामः? तेन कः लाभः इति चेत्, वयं किमर्थं करपत्राणि पठामः इति चेत् तत्र अवगमनार्थं यत् तत्र यदा अवगमनं भवति तत्तु बौद्धिकस्तरे भवति। अत्र किं किम् अस्ति इति अवगमनं भौतिकस्तरे भवति। तदनन्तरं यद्वयं कुर्मः तद् मानसाध्यात्मिकस्तरे अस्ति। तर्हि बौद्धिकस्तरे यद् अवगच्छामः तद् वयं तस्य अभ्यासं कुर्मः, तदानीम् आध्यात्मिकवर्धनं भवति। तर्हि वास्तविक आध्यात्मिकता का इति जनाः न जानन्ति। इत्युक्ते बहु किमपि पठन्ति, एवं भवेत्, श्रद्धा भवेत्, एतद् भवेत्, तत् भवेत्, सर्वं पठामः, परन्तु जीवने तस्य आनयनं कुर्मः वा? यद् पठितं तस्य आनयनं जातं वा अस्माकं जीवनम् इति परीक्षणं कदापि कुर्मः वा? तत्र यदा शृण्मः बहु सम्यक् अस्ति, सम्यक् अस्ति, परन्तु यदा वयं कार्यं कुर्मः तस्य चिन्तनमपि न भवति। यथा अस्माकं पूर्वं व्यवहारः अस्ति तथैव इदानीमपि अस्ति, तेन कः लाभः? लाभः नास्ति खलु। श्रवणेन, केवलं श्रवणेन तस्य जीवने तत्र पालनं नास्ति चेत् कः वा लाभः भवितुमर्हति? को लाभः इति अत्र योगशास्त्रे वयं किं कुर्मः? यत्किमपि वयं पठामः तस्य स्वजीवने आनयनं कुर्मः, स्वजीवने पालनं कुर्मः। तेन किं भवति इति चेत् आध्यात्मिकस्तरे वर्धनं भवति। अतः यत्किमपि वयं वदामः केवलम् एवमेव न वदामः। यदि किमपि वदामः चेत् तस्य स्वजीवने आनयनम् अपेक्षितम् इत्यर्थः। इत्युक्ते केवलं किमपि उक्त्वा, केवलं श्रवणार्थं किमपि उक्तम् इति तथा किमपि नास्ति। यत्किमपि पठामः अवगमनार्थं तद् अन्ततो गत्वा जीवने कथम् आनयनम् इति एव विषयः अस्ति। जीवने किमपि न आनीतं चेत् को लाभः? लाभः एव नास्ति। केवलं श्रवणं, सम्यक् अस्ति, बहु सम्यक् अस्ति, श्रवणार्थम् अहं शृणोमि, प्रतिदिनं शृणोमि, तेन लाभः भवति वा? न, तेन लाभः न भवति। इति कृत्वा तत्र लोके जनाः वास्तविकतया आध्यात्मिकता नाम का इति न जानन्ति। जनानां तु तस्य विषये कोऽपि विचारः एव नास्ति। इत्युक्ते आध्यात्मिकता इति यत् पदमस्ति तस्य अर्थः कः इति तेषाम् अवगमनं नास्ति। इत्युक्ते अस्माकं एतावता तादृशशिक्षा न लब्धा येन आध्यात्मिकता नाम का इति वयं सम्यक्तया अवगन्तुं शक्नुमः। परन्तु योगशास्त्रम् अस्मान् सम्यक्तया बोधयति यत् मानवधर्मः कः इति वयं अवगन्तुं शक्नुमः। तदेव अस्माकं लक्ष्यम् इति अवगन्तुं शक्नुमः। तस्यां दिशि कथं गन्तुं शक्नुमः इति अपि वयं ज्ञातुं शक्नुमः। एतत् सर्वं यानि करपत्राणि सन्ति तानि किमर्थं वयं पठामः इति चेत् अवगमनार्थं। यदा अवगमनं भवति तदानीं तर्करीत्या मार्गः कः इति अवगन्तुं शक्नुमः। अपि च भावजडतायां वयं अस्मान् न स्थापयामः, भावजडतायां न स्थापयामः। इत्युक्ते डाग्मस्, वि गेट् फ्रीड् फ्रम् डाग्मस्। इत्युक्ते येन केनापि किमपि उक्तम् अहम् एवमेव पालनं करोमि, किमर्थम् इति चेत् केनापि मम पूर्वजः मम पूर्वजैः एवम् उक्तम् इति कृत्वा अहं तस्य पालनं करोमि, परन्तु मया परीक्षणं न कृतं तत् सम्यक् अस्ति वा न वा, तेन उक्तम् इति कृत्वा स सम्यक् अस्ति वा इति कथं ज्ञातुं शक्नुमः? इत्युक्ते प्रमाणं किम् इति प्रश्नः भवति खलु। तर्हि यदहं करोमि तत् तर्करीत्या सम्यक् अस्ति वा इति सर्वं वयं परिशीलनं कुर्मः। यदा तत्र भावजडतायां मानवः पतति तदानीं तत्र किं भवति इति चेत् तस्य सम्पूर्णजीवनं इतः ततः गच्छति। इत्युक्ते तत्र उचितः मार्गः न लभ्यते, अन्धकारे एव भवति सर्वदा, अन्धकारे एव सः स्थगितः भवति, मार्गः, उचितः मार्गः न लभ्यते। तर्हि तस्य जीवनमेव नष्टं भवति। तत्र मरणकाले यदा ज्ञानं भवति चेत् तदानीं तु बहु विलम्बः जातः, किमपि कर्तुं न शक्यते। इति कृत्वा उचितसमये
ज्ञानं भवति चेत् उचितसमये एव तस्य पालनमपि अपेक्षितमस्ति। केवलं शृणोमि इति व्यवहारः न स्यात्। तर्हि योगशास्त्रे बौद्धिकस्तरे किम् अस्ति इति वयं जानीमः, तत्तु वास्तविकसाक्षात्कारात् भिन्नम् अस्ति। यद् वयं जानीमः, योगशास्त्रे यदस्ति तद् पठित्वा यद् वयं जानीमः तत्तु वास्तविकसाक्षात्कारात् भिन्नम् अस्ति। तत् केवलं मार्गदर्शनमेव करोति। तर्हि तस्य अभ्यासः अपेक्षितः। तदर्थं किं करणीया इति चेत् साधना करणीया। साधना अस्माभिः सर्वैः अध्येतव्या। तदर्थम् अत्र तत् कथं भवति, अध्ययनं कथं भवति इति चेत् तदर्थं तत्र यदा शिबिरम् आगच्छन्ति तदानीमेव भवितुम् अर्हति। केवलं पठनेन न कोऽपि लाभः। तत्र साधना अध्येतव्या। तर्हि अत्र पठनं केवलं किमर्थम् इति चेत् बौद्धिकस्तरे अवगमनार्थं तर्करीत्या तर्कपूर्ण अस्ति वा एतत् सर्वम् अवगमनार्थं, तदनन्तरं वयं तत्र फुल् स्पीड् अग्रे गन्तुं शक्नुमः। अग्रे गमनं तीव्ररीत्या भवति साधनाद्वारा। तर्हि यत्किमपि वयं कुर्मः तस्य एकमात्र लक्ष्यं किम् इति चेत् पठनं वा भवतु, यत्किमपि वयम् आहारः, यमनियमः, आसनानि यत्किमपि वयं कुर्मः तत् सर्वं साधनायाः वर्धनार्थम् एव। अस्तु, तर्हि इदानीम् अत्र अस्माभिः अत्र अस्माकं करपत्रे किं चर्चितम् इति चेत् ब्रह्म नाम किं, शिवशक्त्यात्मकं ब्रह्म इति ज्ञातम्। अनन्तरं तत्र आदौ एव अस्माभिः ज्ञातं धर्मः कः, मानवधर्मः कः, अस्माकम् अनन्तेषणा अस्ति। तर्हि अनन्तेषणायाः पूर्त्यर्थं मानवैः प्रयत्नः करणीयः। एतत् सर्वम् अस्माभिः अधीतं। तर्हि अस्माकं मूलविषयः कः इति चेत् ब्रह्म अनादि अनन्तसत्ता, तस्य आदिः नास्ति, तस्य कारणं नास्ति, कारणरहितमस्ति ब्रह्म इति उक्तं। तर्हि अत्र आत्मा इति यद् वयं वदामः, जीवात्मा मनसः साक्षी सत्ता वर्तते। मनसः त्रयः अंशाः सन्ति इत्यपि वयं ज्ञातवन्तः, अहं तत्त्वं, महत्तत्त्वम्, अहं तत्त्वं, चित्तम् इति। तर्हि चित्तद्वारा एव अस्माकं ज्ञानं भवति। तर्हि वयं पश्यामः चेत् तत्र कार्यकारणभावरहितः सत्ता का इति चेत् केवलं ब्रह्म एव कार्यकारणभावरहितसत्ता। तत्र तु पुरुषः, अनन्तपुरुषः वर्तते। यः पुरुषः अंशः अस्ति ब्रह्मणि, अतः एव शिवशक्त्यात्मकं ब्रह्म इति वयं वदामः इति। तत्र एतत् सर्वम् अस्माभिः चर्चितं। तत्र केवलं पुरुषः एव स्वतन्त्रः वर्तते, तत्र मनः तु स्वतन्त्रं नास्ति। मनः तु पुरुषम् आश्रित्य एव वर्तते। तत्र अब्सल्यूट् इण्डिपेण्डेन्स् केवलं पुरुषस्य एव वर्तते इति वयं दृष्टवन्तः। अत्र प्रकृतेः गुणाः सन्ति। प्रकृतिः अपि अनादि अनन्तसत्ता वर्तते, तस्य गुणाः सन्ति। तत्र सगुणब्रह्मणि प्रकृतिः पुरुषं गुणान्वितं करोति, तदानीं जगत् सृष्टं भवति। निर्गुणब्रह्मणि प्रकृतिः पुरुषं तत्र प्रभावितं न करोति इति कृत्वा जगत् नास्ति। तत्र प्रकृतेः गुणाः सन्ति, परन्तु पुरुषः तस्याम् अवस्थायां बलवान् अस्ति प्रकृतेः अपेक्षया इति कृत्वा सः प्रभावितः न भवति इति अस्माभिः उक्तं। तर्हि ब्रह्मणः मापनं शक्यते वा इत्यपि अस्माभिः चर्चितम्। अस्माभिः उक्तं यत् ब्रह्मणः मापनं न शक्यते। ब्रह्म बहु सूक्ष्मवस्तु वर्तते, तस्य मापनं न शक्यते। पञ्चभूतैः तस्य मापनं, यद् यन्त्रं पञ्चभूतैः निर्मितं तेन यन्त्रेण ब्रह्मणः मापनं न शक्यते। तर्हि मनः द्वारा मापनं शक्यते वा इति चेत् मनः द्वारा अपि मापनं मनसः द्वारा अपि मापनं न शक्यते। यतोहि तत्र किमपि कर्तव्यं चेत् अहं तत्त्वद्वारा एव कर्तव्यं, परन्तु अहं तत्त्वस्य ब्रह्मणः पुरुषेण सह कदापि सम्पर्कः नास्ति, यतोहि मध्ये महत्तत्त्वं वर्तते। यदा अत्र अहं तत्त्वद्वारा ब्रह्मणः साक्षात्कारं कर्तुं प्रयत्नं कुर्मः तदानीम् अहं तत्त्वं महत्तत्त्वे लीनं भवति इति कृत्वा महत्तत्त्वं तु किमपि कर्तुं न शक्यते इति कृत्वा ब्रह्मणः मापनं मनसः द्वारा अपि न शक्यते इति अस्माभिः उक्तं। तर्हि
प्रकृतिः इति अद्वितीया शक्तिः अस्ति, पुरुषं गुणान्वितं करोति, तर्हि निर्गुणावस्थायां सा अस्ति, गुणाः सन्ति, परन्तु प्रकृतिः बलहीना वर्तते इति कृत्वा सा प्रभावितं कर्तुं न शक्यते। इत्युक्ते सुषुप्तावस्थायां प्रकृतिः अस्ति इति किमपि नास्ति, तत्रापि जागृता एव अस्ति, परन्तु किमपि कर्तुं न शक्नोति इति अस्माभिः उक्तं। तर्हि जगत् कथं सृष्टं, सगुणब्रह्मणि जगत् कथं सृष्टम् इति चेत् तत्र पुरुषः एव सामग्री अस्ति, पुरुषद्वारा एव जगत् निर्मितमस्ति, तत्र प्रकृतिः सहायं करोति। प्रकृतिः तादृशी शक्तिः अस्ति यत् पुरुषस्य आकारं, पुरुषस्य कृते आकारं ददाति, येन तत्र जगत् सृष्टं भवति। पुरुषः निर्गुणब्रह्म वा भवतु सगुणब्रह्म वा भवतु, उभयत्र तत्र सत्ता समाना अस्ति। इत्युक्ते निर्गुणब्रह्म भिन्नं, सगुणब्रह्म भिन्नम् इति न, ब्रह्म तु एकमेव। यथा रामः अस्ति, जाग्रतावस्थायाम् अस्ति, सुषुप्तावस्थायाम् अस्ति इति अस्ति चेदपि तत्र तु अवस्थाद्वयम् अस्ति, परन्तु रामः तु एकः एव। एवमेव ब्रह्म एकमेव वर्तते, तस्य भिन्न तस्य अवस्थाद्वयं वर्तते। एकं तु निर्गुणावस्था, सगुणावस्था इति अवस्थाद्वयं वर्तते इति अपि अस्माभिः चर्चितम्। एकक्षणं, क्षम्यताम्, एकक्षणम्। क्षम्यताम्, अस्तु। अत्र उक्तमस्ति, तर्हि अत्र सगुणब्रह्मणि प्रकृतिः बलवती अस्ति इति उक्तं। तस्याः शक्तिः सर्वत्र समाना वर्तते, निर्गुणब्रह्मणि वा सगुणब्रह्मणि वा तस्याः शक्तिः समाना वर्तते, परन्तु इत्युक्ते तत्र तस्याः शक्तिः समाना वर्तते, तथापि निर्गुणब्रह्मणि सा किमपि कर्तुं न शक्यते इति चेत् तत्र पुरुषस्य बलम् अधिकं वर्तते। इत्युक्ते पुरुषः अनुमतिं न ददाति, अनुमतिं ददाति चेत् तदानीमेव प्रकृतिः किमपि कर्तुं शक्नोति। अतः वयं वदामः शिवशक्त्यात्मकं ब्रह्म इति वयं वदामः। अस्तु, तावत् एतावता प्राप्तम् आसीत्। इदानीं अग्रे गन्तुं शक्नुमः। एकक्षणम्। अस्तु, इदानीं कोऽपि पठति वा अग्रे? मम स्क्रीन् दृश्यते वा? ओके ओके। स्क्रीन् न दृश्यते वा? परन्तु मम समीपे भवत्या प्रेषितं खलु लिङ्क्, अद्यतनवर्गस्य पाठः मम समीपे इदानीम् आगच्छति। ओके, तर्हि अत्र इतः पठतु। सरला भगिनी पठति वा? भगिनि, आं कृपया। सगुणः पुरुषः वा गुणान्वितचैतन्यं निर्गुणस्य अथवा गुणरहितचैतन्यस्य अन्तः भवति। प्रकृत्या यत्र पुरुषः गुणान्वितः स सगुण इति उच्यते। अस्माभिः पूर्वं दृष्टं यत् परम अवस्थायां ब्रह्म वा ब्रह्मस्वरूपं गुणरहितचैतन्यम् अस्ति इति। अतः सगुणब्रह्म वा गुणसहितचैतन्यं वा ब्रह्मस्वरूपस्य परम अवस्था नास्ति, तथापि ब्रह्म इति उच्यते, यतोहि प्रकृति पुरुषौ द्वौ अपि स्तः।
पुनः समुद्रे हिमपर्वतस्य उदाहरणं गृहीत्वा सगुणब्रह्म किम् इति व्याख्यातुं शक्यते। वायुमण्डलस्य विविधतायाः कारणात् समुद्रस्य किञ्चित् जलं हिमपर्वतरूपेण परिवर्तते। यदि वयं समुद्रस्य निर्गुणब्रह्मणा सह तुलनां कुर्मः तर्हि हिमपर्वतस्य सगुणब्रह्मणा सह तुलना स्यात्। सगुणब्रह्मणि पुरुषेण सह हिम तुल्य यः जलं घनीकरोति तस्य तुलना प्रकृत्या सह च भवति। सागरस्य अघनीभूतं जलं निर्गुणब्रह्मणि पुरुषस्य संकेतः। समुद्रस्य हिम अपरिवर्तितं जलं च केवलं जलस्य द्वौ भिन्नौ आकारौ स्तः। केवलं भेदः अस्ति च यत् केषुचित् स्थानेषु वातावरणं हिमरूपेण परिवर्तयितुं समर्थं भवति। समुद्रस्य अन्येषु भागेषु वायुमण्डल हिमरूपेण परिवर्तयितुं न शक्नोति। हिम केवलं भगिनी उपरि करोति किञ्चित् अधोभाग अस्तु। आम् इदानीं भगिनी गुणरहितचैतन्यम् अस्ति इति, अतः सगुणब्रह्म वा गुणसहितचैतन्यं वा ब्रह्मस्वरूपस्य परम अवस्था नास्ति। तथापि ब्रह्म इति उच्यते यतो इति पठितवन्तः। सगुणब्रह्मणि पुरुषेण सह हिमतुल्य इति अपि पठितवन्तः। समुद्रस्य हिम अपरिवर्तितं जलं च केवलं जलस्य द्वौ भिन्नौ आकारौ स्तः। केवलं भेदः अस्ति यत् केषुचित् स्थानेषु वातावरणं हिमरूपेण परिवर्तयितुं समर्थः भवति। समुद्रस्य अन्येषु भागेषु वायुमण्डलं हिमरूपेण परिवर्तयितुं न शक्नोति। हिम केवलं जलस्य परिवर्तितं रूपं भवति, परन्तु वयं तत् जलं वक्तुं न शक्नुमः। केवलं परिवर्तितं जलरूपम् इति स्वीकरणीयं भवति। तथैव वयं सगुणब्रह्म परब्रह्म अथवा ब्रह्मस्वरूपम् इति वक्तुं न शक्नुमः। सगुणब्रह्म केवलं ब्रह्मस्वरूपस्य अन्य दशा एव। अतः ब्रह्मस्वरूपस्य वा परब्रह्मण वा साक्षात्काराय निर्गुणब्रह्म ज्ञातव्यं भवति। सगुणब्रह्मण अनुभूतिमात्रेण परम अवस्थायाः प्राप्तिपर्यन्तं वयं न गच्छामः, यतः सगुणब्रह्म केवलं परमपदस्य अन्यास्ति एव। तो इदानीं यत् भवती उक्तवती तत् संक्षेपे दत्तम् अस्ति। ब्रह्म इति वयं जानीमः, निर्गुणब्रह्म सगुणब्रह्म। तो तत् कथं वयं ब्रह्म एकमेव अस्ति, तो कथं वयं भागं विभजनं कुर्मः, एक निर्गुण एक सगुणब्रह्म इति। ब्रह्म एकमेव अस्ति इति अस्ति, किन्तु यथा दशाद्वयं अस्ति, एक सगुणब्रह्म, अन्य अस्ति निर्गुणब्रह्म। यथा पूर्वं जागृतराम वा सुप्तराम एकमेव राम अस्ति। एक जागृत एकदिशाया अवस्थायां स जागृत अस्ति, अन्य अवस्थायां सः सुप्तः अस्ति इति केवलं भेदः अस्ति। अथ भेदः कथं भवति निर्गुणसगुणब्रह्मणस्य इति अस्ति प्रकृति प्रभावेन। यदि प्रकृत्या प्रभावः भवति तत्र किं ब्रह्म यत् निर्गुणब्रह्म अस्ति, या वयं पूर्वं दत्तवन्तः भूमाचैतन्यम् अणुचैतन्यं वा यत् ब्रह्मस्वरूपः अस्ति, तत् पूर्वं यद् निर्गुणब्रह्म अवस्थायां तत् बलवत् भवति, प्रकृति तस्य अधीनम् अस्ति। तस्य वयं वक्तुं शक्नुमः प्रकृति सुप्ता अस्ति तत्र। यदि प्रकृति जागृता भवति तदानीं ब्रह्मणं गुणान्वित भवति। ब्रह्म
गुणान्वित भवति इति अस्ति। तो इति प्रकृति तु गुणात्मका अस्ति। तो तमो रजो सतो गुण इति प्रभावेन ब्रह्मणस्य ब्रह्मणः परिवर्तितं भवति। ब्रह्मण परिवर्तितम् इति केवलम् अवस्थायाः भिन्नं रूपम् अस्ति। तो इति यदि प्रकृतिप्रभावेन ब्रह्म वर्तते तत् वयं सगुणब्रह्म वदामः। यदि प्रकृतिप्रभावः नास्ति तत् वयं निर्गुणब्रह्म वदामः। तद्गुणातीत अस्ति, अक्रिया अचल इति वयं वदामः। किन्तु यदि सगुणब्रह्म अस्ति तत् वयं वदामः कर्ता भर्ता हर्ता इति अस्ति इति वयं वदामः। अस्य तुलना वयं कथं कुर्मः इति बोधनार्थं समुद्रस्य उदाहरणं दत्तमस्ति। समुद्रस्य जलं यत् अस्ति तत् वयं तुलना भवति ब्रह्मस्वरूपे, यत् ब्रह्म अस्ति निर्गुणब्रह्म इति जलं। किन्तु यदि समुद्रे वयं हिमपर्वत इति कुत्रचित् इति पश्यामः तत् अस्ति सगुणब्रह्म इति सगुणब्रह्म यत् साकार भवति इति वक्तुं द्रष्टुं शक्नुमः। किन्तु कथं हिम भवति वायुमण्डलस्य प्रभावेन। तर्हि वायुमण्डलस्य यत् प्रभावः जलम् उपरि भवति तत् हिम परिवर्तनं भवति तत्र। इति यत् ब्रह्म यत् वयं उक्तवन्तः जल तुलना अस्ति। यदि वायुमण्डलम् अस्ति वयं तस्य तुलना प्रकृत्याः सह कुर्मः। इति वायुमण्डलस्य प्रभावेन ब्रह्मस्य परिवर्तनं इति सगुणब्रह्म भवति। तो हिम यत् अस्ति तत् उदाहरणं तुलना अस्ति ब्रह्मणा सह सगुणब्रह्मणा सह भवति तुलना हिमस्य इति भगिनी अस्ति साधु। आमाम् आमाम् इति एव अस्ति भगिनी, सम्यक्तया उक्तवती। ओके, समीचीनतया उक्तवती। इत्युक्ते यद् अस्य विषये अस्माभिः गतवर्गे अपि दृष्टमासीत् यत् अत्र सगुणब्रह्मणि प्रकृतिः बलवती अस्ति, तर्हि सृष्टिः जायते इति अस्माभिः दृष्टं। तस्य अवगमनं कथं भवति इति चेत् तत्र समुद्रः वर्तते, तत्र समुद्रस्य जलं निर्गुणपुरुषः इति वयं चिन्तयामः चेत् तत्र केषुचित् स्थलेषु वायुमण्डलस्य प्रभावेन हिमपर्वतः भवति। हिमपर्वतः यद्भवति, हिमपर्वतः अपि जलमेव खलु, हिमपर्वतः जलमेव। तर्हि परन्तु तत्र वायुमण्डलस्य प्रभावस्य कारणेन तत्र जलस्य परिवर्तितरूपम् अस्ति। तद् हिमपर्वतः सगुणब्रह्म इति अवगन्तुं शक्नुमः। अत्र अन्यत्र सर्वत्र जलस्य समुद्रं यद्वर्तते तद् निर्गुणपुरुषः इति वयं वक्तुं शक्नुमः। अतः हिमपर्वतः अपि जलमेव इति कृत्वा तत्तु भिन्नम् इति नास्ति। ब्रह्म तु एकमेव, जलं ब्रह्म इति चेत् एकमेव अस्ति, सगुणब्रह्मणि वा निर्गुणब्रह्मणि वा, केवलं तस्य अवस्थाद्वयम् इति वयं सम्यक्तया अवगन्तुं शक्नुमः अत्र अस्मिन् परिच्छेदे। तर्हि केवलं सगुणब्रह्मणः साक्षात्कारेण तत्र मुक्तिः एव भवति, मोक्षः न लभ्यते। तर्हि अत्र मया उक्तं तत्र साधनाद्वारा यदा अत्र अस्माकं मनः तत्र सगुणब्रह्मणः मनसा यदा ऐक्यं भवति तदानीं तत्र सविकल्पसमाधिः इति वयं वदामः। यदा साधनाद्वारा क्रियते समाधिः इति वयं वदामः। अस्माकं मनसः सगुणब्रह्मणः मनसा ऐक्यं भवति चेत् सविकल्पसमाधिः इति वयं वदामः। यदा तत्र साधनायां अत्र मनः एव सम्पूर्णतया विलीनं भवति
तर्हि मनः एव नास्ति, तर्हि जीवात्मनः परमात्मनः ऐक्यं यदा भवति तदानीं तत्र निर्विकल्पसमाधिः इति वयं वदामः। तदेव मरणसमये यदा तत्र अस्माकं मनः सगुणब्रह्मणः मनसा ऐक्यं भवति तत्तु तत्र मुक्तिः इति वयं वदामः। मरणे यदा मनः सम्पूर्णतया गतमस्ति तदानीं तत्र मनः संस्काराः न सन्ति, मनः सम्पूर्णतया संस्काराः नष्टः, मनः सम्पूर्णतया गतं, तदानीं तु तत्र वयं किं वदामः, मोक्षः इति वयं वदामः। अस्तु, तर्हि किञ्चित् अग्रे गच्छामः। अस्तु, तर्हि विजयभगिनी पठति वा? आं महोदय, अहं पठामि वा? श्रूयते खलु? नमस्कारः महोदय। का अस्ति, का पठति इति वदति? शान्ता भगिनी वा? विजया शान्ता भगिनी, ओके ओके। विजया भगिनी, अत्र शान्ता भगिनी कदापि भगिन्या कदापि न पठितम् इति कृत्वा अद्य तस्याः अवसरः भवतु वा? आमाम्। अस्तु अस्तु अस्तु, शान्ता भगिनी पठतु। नमस्कारः। तर्हि सगुणः वा निर्गुणः भगवान् कः? भगवान् इति संस्कृतशब्दस्य उत्पत्तिः भग योगः मतु। भग इति प्रातिपदिकात् मतुप् इति प्रत्ययस्य योजनेन भगवान् इति शब्दः लभ्यते। मतुप् इति प्रत्ययस्य अर्थः अस्ति अस्य अस्मिन् वा। भगः यस्य वर्तते सः भगवान् इत्यर्थः। भग इत्यस्य अर्थः निरपेक्षशक्तिः, परोपकारः, प्रकाशः च। भगवान् अतः ज्योतिर्मयः, मङ्गलमयः, सर्वशक्तिमान् च। अतः भगवतः एते गुणाः सन्ति। भगवान् एवं गुणान्वितः पुरुषः, निर्गुणब्रह्मणि पुरुषः न गुणान्वितः। स्क्रीन् उपरि करोतु भगिनी। सगुणब्रह्मणि सः गुणान्वितः। एवं भगवान् केवलं सगुणब्रह्म एव, निर्गुणब्रह्म एव, ब्रह्मणः वा ब्रह्मस्वरूपस्य परमास्थितिः वर्तते। ब्रह्म केवलं तस्य अन्या स्थितिः। अतः भगवान् ब्रह्म स्वरूपस्य वा परमावस्थायाः वा साक्षात्कारः नास्ति। ब्रह्मस्वरूपं ज्ञातुं भगवन्तम् अतिक्रम्य निर्गुणब्रह्मणः साक्षात्कारः कर्तव्यः। तत्सत्ता एव प्राप्तव्या भवति। वदति वा भगिनी? अहं प्रयत्नं करोमि। भगवान् इति शब्दः भग एवं मतुप् इति योजनेन भवति। भग इति अर्थः वर्तते इति अर्थः भगः। मतुप् इति प्रत्ययः अस्ति, तस्य योजनेन एव भगवान् इति अस्माकं जानीमः। मतुप् इति अर्थे अस्य अस्मिन् वा। भगवान् निरपेक्षशक्तिः, परोपकारः भवति, प्रकाशः भवति। अतः वयं ज्योतिरूपेण, मङ्गलरूपेण तथा सर्वशक्तिमान् अस्ति, सः एव शक्तिमान्, सः एक एव सर्वोपरि अस्ति इति वयं जानीमः। अत एव वयं भगवान् तेजोमयः अस्ति, बलवान् अस्ति, सः एव वयं सर्वं ददाति इति वयं
ज्ञानं भवति। अतः भगवतः एते गुणाः सन्ति। वयं गुणवान् पुरुषः इति वयं वदामः। निर्गुणब्रह्मणि पुरुषः न गुणान्वितः। भगवान् एव पुरुषः अस्ति। वयं सर्वे प्रकृतिरूपेण तस्य आधिक्यम् अनुभवन्ति। सगुणब्रह्मणि यदा यः सः वयं सगुणरूपेण धारयन्ति तथा सः गुणान्वितः भवति। सः न एवं सगुणब्रह्मः निर्गुणब्रह्मः अपि अस्ति। ब्रह्मस्वरूपः परमस्थितिः वर्तते। ब्रह्मस्वरूपम् इति अर्थे भगवान् एकम् एव अस्ति इति। तस्य अन्या स्थितिः परम अवस्था अति साक्षात्कारं। यदि वयं भगवान् पुरुषरूपेण तस्य साक्षात्कारं कुर्मः ततः निर्गुणस्य परमानन्दं वयम् अनुभवामः। तत् सत्ता एव प्राप्तायाः भवति इति अहं चिन्तयामि। धन्यवादः। हा, समीचीनं भगिनि। तर्हि अत्र सगुणब्रह्म किं निर्गुणब्रह्म किम् इति अत्र उक्तं। तर्हि भगवान् इति शब्दस्यापि व्युत्पत्तेः विषये अत्र उक्तमस्ति। भग प्लस् मतु भगवान् इति भगवत् इति प्रातिपदिकं भगवान् इति रूपं भगवान् इति शब्दः लभ्यते। मतुप्रत्ययस्य अर्थः तु अस्य अस्मिन् वा इति वयं जानीमः। भगः इत्युक्ते तत्र भगः यस्य वर्तते सः भगवान्। भगः इत्युक्ते ऐश्वर्यम् इत्युक्ते शक्तिः, निरपेक्षशक्तिः, प्रकाशः इति वयं वक्तुं शक्नुमः। सर्वशक्तिमान् इत्यर्थः। भगः इत्युक्ते तत्र गुणाः यत्र सन्ति। भगवान् इत्युक्ते गुणसहितः पुरुषः इत्यर्थः। निर्गुणब्रह्मणि गुणरहितः पुरुषः निर्गुणब्रह्म इति वयं वदामः। इति एवं रीत्या सगुणब्रह्म निर्गुणब्रह्म अनयोः भेदः कः इति वयं वक्तुं शक्नुमः। तत्र ब्रह्म तु एकमेव, परन्तु अवस्थाद्वयम् इति अवगन्तुं शक्नुमः। भगवान् ब्रह्मस्वरूपस्य वा परमावस्थायाः वा साक्षात्कारः नास्ति। इत्युक्ते केवलं सगुणब्रह्मणः प्राप्तिः यदा भवति तदानीं परमावस्थायाः प्राप्तिः न भवति। तत्तु मुक्तिः इति वयं वदामः। मुक्तिः अस्ति चेदपि पुनर्जन्म न भवति, परन्तु अस्माकं लक्ष्यं तु मोक्षः अस्ति। मोक्षः तु तत्र निर्गुणब्रह्मणा सह ऐक्यम् एव मोक्षः। निर्गुणब्रह्मणः साक्षात्कारः एव मोक्षः इति वयं वदामः। तत्सत्ता एव अस्माभिः प्राप्तव्या। निर्गुणब्रह्मणः प्राप्तिः एव अस्माकं लक्ष्यम् अस्ति इति कृत्वा तत्र इदं करपत्रं समाप्तं। तर्हि ब्रह्म नाम किम् इति करपत्रं समाप्तं। तर्हि अत्र एका टिप्पणी वर्तते। तद् विजया भगिनी पठति वा? आं महोदय, पाठटिप्पणी। एतत् भवत्या इदानीं प्रेषितं खलु ग्रूप् मध्ये, एतत् तत्र किमपि नास्ति एव। तर्हि इदानीं सा उक्तवती किमपि न। तत्र एकवारभ्य 45 पेजेस् पर्यन्तम् अस्ति अत्र भवत्या एतत् प्रेषितं ग्रूप् मध्ये। आमां वर्तते। तत्र वर्तते वा? आं वर्तते, मया दृश्यते। पुटसङ्ख्या किं महोदय? न इदानीं यद् करपत्रं भवती पठति, यद् करपत्रं पठ्यमानम् अस्ति, यद् मया प्रदर्शितं तत्र पठतु। तत्रैव अन्ततो गत्वा एका टिप्पणी वर्तते, तदेकवारं पठतु इति मया प्रार्थितम्। अस्तु। पुरुषः किमर्थम् अल्पायां सहना अवस्थायाम् अस्ति, अथवा प्रकृतिः कियत् कालं यावत् पुरुषं चोदयितुं
इष्टवती इति प्रश्नः न उद्भवति किमर्थं चेत् कारणसम्बन्धः केवलं मानसिककर्म एव सगुणब्रह्मणः एवं भूमा मनसः वा अनुमनसः अस्तित्वं नासीत् महत्तत्वम् अहं तत्त्वम् इत्यादयः न सृष्टाः अतः एव कार्यकारणनियमः कारणसम्बन्धः नासीत् ब्रह्मसृष्टिहेतोः अनुसन्धानं तथा मनसा अतीतः वर्तते ब्रह्म अपि तस्य अस्तित्वस्य कारणं न जानाति इति वेदे नैषधीययुक्ते उक्तम् एतत् सर्वथा सत्यम् अस्ति ब्रह्म अकारणम् इति वक्तुं न शक्नुमः यदि ब्रह्म तस्य सृष्टेः कारणं ज्ञातवान् स्यात् यदि ब्रह्म कारणरहितं न स्यात् तर्हि तत् ब्रह्म कार्यकारणनियमस्य कारणसम्बन्धस्य व्याप्तेः अन्तः आगतं स्यात् अन्येषां पूर्वसूचितानां वस्तूनां निर्माणं कर्तव्यं स्यात् येन तस्य अनन्तस्वभावाः घटते अस्तु अत्र पुरुषः किमर्थम् अल्पायां सहना अवस्थायाम् अस्ति अथवा प्रकृतिः कियत् कालं यावत् पुरुषं चोदयितुम् इष्टवती इति प्रश्नः न उद्भवति किमपि आदिः अन्तः इति नास्ति सर्वत्र तत् समये इदानीं पुरुषः किमर्थम् अत्र अल्पायाम् इत्युक्ते अत्र किञ्चित् कालमेव समयः अत्र बृहत् नास्ति समयः अस्ति वा नास्ति वा इति अपि वयम् अत्र प्रचोदयितुम् अनन्तरम् अत्र समीचीनतया वक्तुं न शक्नुमः एव कियत्कालं यावत् पुरुषं चोदयितुम् इष्टवती इति प्रश्नः अत्र न उद्भवति एव एतत् बृहत् अत्र बृहत् रूपेण अत्र सूक्ष्मतया अस्ति एव अतः प्रश्नः एतत् विषये न उद्भवति किमर्थं चेत् कारणसम्बन्धः केवलं मानसिककर्म एव कार्यमस्ति चेत् कारणमस्ति अत्र कारणमस्ति चेत् कार्यमस्ति अतः तत्र कारणसम्बन्धः केवलं मानसिककर्म एव अत्र तिष्ठति सगुणब्रह्मणः पूर्वं भूमा मनसः वा अनुमनसः अस्तित्वं नास्ति सगुणब्रह्मणः विषये स्वीकुर्मः चेत् तत्र भूमा अवस्थायामपि अस्ति नास्ति अनन्तरम् अत्र अनुमनसः अस्तित्वम् अत्र अस्ति वा नास्ति वा इति स्वीकुर्मः चेत् तत्र चिन्तयामः चेत् तत्र एतत् अस्तित्वं नास्ति इति सगुणब्रह्मविषये महत्तत्वम् अहं तत्त्वम् इत्यादयः न सृष्टाः एतदपि अत्र सृष्टिः न अभवत् इति अतः एव कार्यकारणनियमः नास्ति एव पुरुषविषये अत्र कार्यकारणनियमः अस्ति परन्तु अत्र सगुणब्रह्मणः विषये स्वीकुर्मः चेत् तत्र कार्यकारणनियमः नास्ति एव ब्रह्मसृष्टेः हेतोः अनुसन्धानं तथा मानसातीतः वर्तते मनसा अतीतः ब्रह्मसृष्टिः हेतोः अत्र सृष्टिः हेतुः भवति एव नास्ति चेत् अत्र सृष्टिः न भवति सृष्टिः हेतोः अत्र अनुसन्धानं तथा मनसा एव एतत् सर्वम् अतीतः इति ब्रह्म अपि तस्य अस्तित्वस्य कारणं न जानाति अस्तित्वस्य विषये अस्ति वा नास्ति वा इति तत्र चिन्तनं भवति चेत् अत्र ब्रह्म अपि अस्तित्वस्य कारणं न जानाति इति
वेदे नैषधीयसूक्तेः अत्र एतत् विषये दत्तम्। एतत् सर्वथा सत्यमस्ति, ब्रह्म सत्यम् इति वयं जानीमः। ब्रह्म अकारणम् इति वक्तुं न शक्नुमः। यदि ब्रह्म तस्य सृष्टेः कारणं ज्ञातवान् स्यात्, सृष्टिः भवति, एतत् विषये कारणं सः एव जानाति। अत्र अकारणम् इति न वक्तुं शक्नुमः एव। यदि ब्रह्म कारणरहितं न स्यात् तर्हि तत् ब्रह्मकार्यकारणनियमस्य व्याप्तेः अन्तः आगतं स्यात्। इदानीम् अत्र ब्रह्म कारणरहितम् अस्ति चेत् अत्र सृष्टिः कथं भवति इति, तत्र सृष्टिः न भवति एव। कारणमस्तित्वम् अस्ति इत्येव वयं स्वीकुर्मः चेत् एव अत्र सृष्टिः भवति। कार्यकारणनियमस्य अत्र व्याप्तेः अन्तः आगतं स्यात्। तत्र अन्येषां पूर्वसूचितानां वस्तूनां निर्माणं कर्तव्यं स्यात्, येन तस्य अनन्तस्वभावः विघटते। घटते इत्युक्ते अत्र पूर्णतया किमस्ति, अत्र सङ्घर्षणं भवति इति। एतदेव भवति खलु महोदय अत्र? आम् आं भगिनि, समीचीनम्। इत्युक्ते अत्र किम् उच्यमानम् अस्ति इति चेत्, तत्र विवरणं यदा कृतं तत्र निर्गुणावस्थायां निर्गुण अवस्था इत्युक्ते तत्र घनीभूतः वर्तते, अपि च तत्र सगुण ब्रह्मणि इतोपि घनीभूतं नास्ति, इत्युक्ते घनीभूतं किञ्चित् न्यूनं वर्तते, अल्पावस्थायां वर्तते इति एवं रीत्या वर्णनं कृतं। तत् केवलम् अस्माकम् अवगमनार्थम् अत्र उक्तमस्ति। वस्तुतः तत्र एतत्तु ब्रह्म तु अस्माकं मानसातीतः वर्तते। मनसाद्वारा तस्य वर्णनमपि कर्तुं न शक्नुमः, केवलम् अवगमनार्थम् एवम् इति वयं वदामः, परन्तु वास्तविकतया तत्र कारणरहितः अस्ति। ब्रह्म तु कारणरहितं वर्तते। यदि ब्रह्मणः विवरणं वयं कर्तुं शक्नुमः तदानीं तत्र ब्रह्म तत्र कारणरहितम् इति वक्तुमपि न शक्नुमः। अतः केवलम् अवगमनार्थम् एवं वदामः यत् सगुणब्रह्मणि तत्र अल्पघनीभूतं वर्तते, परन्तु निर्गुणब्रह्मणि घनीभूतं वर्तते इति। एतत् सर्वं केवलम् अवगमनार्थं वयं वदामः। वस्तुतः एतस्य वर्णनं वयं कर्तुं न शक्नुमः, मानसातीतं वर्तते इति। यदि सम्यक्तया तत्र निरूपयितुं शक्नुमः तदानीं तत्तु अनन्तसत्ता इति वक्तुं न शक्नुमः खलु। इत्युक्ते किमपि दृश्यते तस्य सम्यक्तया वर्णनं वयं कर्तुं शक्नुमः चेत् तत्तु अनन्तसत्ता इति वक्तुं न शक्नुमः। तत्तु एकस्मिन् देशे एकस्मिन् काले वर्तते इति कृत्वा अनन्तसत्ता इति कदापि वक्तुं न शक्नुमः। तत्तु ब्रह्म तु बहु सूक्ष्मं वर्तते, तस्य दर्शनं न शक्यते इति कृत्वा तत्र अस्माभिः एवम् उक्तं खलु। तत्र सूक्ष्मं वर्तते, द्रष्टुं न शक्यते, परन्तु तस्य वर्णनं कथं कर्तुं शक्नुमः इति चेत् एवं रीत्या उक्तं। तत्र एकत्र घनीभूतं बहु घनीभूतं वर्तते, अन्यत्र तावत् घनीभूतं नास्ति इति एवं रीत्या वर्णनं कृतं। परन्तु वस्तुतः केवलम् अवगमनार्थम् एवम् उक्तं। वस्तुतः ब्रह्मणः वर्णनमेव न शक्यते, यतोहि ब्रह्म तु मानसातीतं वर्तते इति कृत्वा एव ब्रह्म किमर्थं तत्र जगत् सृष्टम् एतत् सर्वं वयं न वक्तुं शक्नुमः वस्तुतः। तदेव तत्र वेदे अपि नासदीयसूक्ते अपि एवमेव उक्तमस्ति इति। सम्यक्तया वर्णनं कर्तुं शक्यते चेत् तत्तु अनन्त अनादिसत्ता भवितुं नार्हति इति अस्ति। अस्तु, तर्हि अत्र कोऽपि प्रश्नः अस्ति वा? अस्तु, तर्हि अग्रिमसप्ताहात् तत्र नूतनं करपत्रं वयं पठितुं शक्नुमः। संसारः कः, अयं संसारः कः इति विषयः अस्ति। तत्र करपत्रं मया प्रेषितं, प्राप्तं खलु? आं महोदय, एतदेव मम सङ्गणके इदानीम् अत्र मया अत्र सेव् कृतमस्ति। अस्तु अस्तु, तर्हि इदानीं वयं प्रायः एकं परिच्छेदं पठितुं शक्नुमः। इदानीं समयः अस्ति किञ्चित्, एकं परिच्छेदं पठितुं शक्नुमः। तत्र किं सरला भगिनी पठति वा?
स्क्रीन् दृश्यते वा? अस्तु भगिनि। आम् आम्। ब्रह्म बहुलानाम् अणुचैतन्यानां परमं बहुलम् इत्यत्र तत् समग्रतया चैतन्यम् इति उच्यते। पूर्वदर्शितं यत् प्रत्येकम् अणुचैतन्यं कारणरहितम् अस्ति इति, तथैव ब्रह्म अपि यत् सर्वेषाम् अणुचैतन्यानां बहुलम् अस्ति तत् अनन्तम् एव भवितुम् अर्हति। यदा अणुचैतन्यानां बहुलता अनन्ता भवति, अतः अणुचैतन्यानां संख्या अनन्ता भवेत्। अत्र प्रश्नः उदेति यत् कथं ब्रह्म सर्वेषाम् अणुचैतन्यानां बहुगुणम् अभवत्। किं ब्रह्मणः पूर्वम् अणुचैतन्यानाम् अनन्तसंख्या आसीत्? ब्रह्म स्वम् अनन्तभागेषु गुणयति, अतः अणुचैतन्यानां बहुलम् इति उच्यते। ब्रह्म बहुलानाम् अणुचैतन्यानां परमं बहुलम् इत्यत्र तत् समग्रतया चैतन्यम् इति। अस्तु, वयं जानीमः ब्रह्म तु इति सगुण निर्गुण ब्रह्म पर अस्ति। कथं वयं यथा सगुणब्रह्म अस्ति तत् तदनन्तरं जीवात्मा इति यत् भवति तत् अणुचैतन्यं वयं वदामः। तत् बहुलं कथं एकस्मात् कथं बहुलम् इति भवति इति कथं वयं वदामः। समग्र यदि अणुचैतन्यम् अस्ति तस्य बहवः समूह इति यदि वयं वदामः तत् इति बहवः अणुचैतन्यानां समूह इति समग्रचैतन्यम् इति वदामः, या सगुणब्रह्म इति वदामः। साधु भगिनी? न, इत्युक्ते तत्र किम् अस्ति इति चेत् अणुचैतन्यानि यानि सन्ति तेषां यदा तत्र समग्रतया सगुण तेषां समग्रतया ब्रह्म इति न वक्तुं शक्यते। ब्रह्म तु इतोपि ततोपि विस्तृतं वर्तते। तत्र यद् अणुचैतन्यं वर्तते तस्य अभिप्रकाशः जातः, परन्तु अणुचैतन्यरूपेण इतोपि चैतन्यानि सन्ति यत्तु बीजावस्थायाम् अपि अस्ति, बीजावस्थायाम् अस्ति। तर्हि सगुणब्रह्म विच् इस् इन् पोटेन्शियल् फार्म्, इत्युक्ते सगुण ब्रह्म इस् नाट् द अव्यक्त अवस्थायाम् अपि अस्ति, व्यक्तावस्थायाम् अणुचैतन्यं जीवात्मरूपेण वर्तते। अव्यक्त अवस्थायाम् अपि जीवात्मनः बीजावस्थायां वर्तते इति कृत्वा सगुणब्रह्म इतोपि विस्तृतं वर्तते। अणुचैतन्यानां समग्ररूपेण एव सगुणब्रह्म इति न। अस्तु, पूर्वदर्शितं यत् प्रत्येकम् अणुचैतन्यं कारणरहितमस्ति। तो वयं जानीमः कि निर्गुणब्रह्म यत् अणुचैतन्यम् अस्ति तस्य कोऽपि कारणं नास्ति। यदि प्रकृति प्रभावः भवति तदानीम् एव तस्य व्यक्तिरूपेण इति प्रदर्शितं भवति, किन्तु वस्तुतः अणुचैतन्यम् अपि कारणरहितम् अस्ति। तथैव ब्रह्म अपि यत् सर्वेषाम् अणुचैतन्यानां बहुलम् अस्ति तत् अनन्तमेव भवितुम् अर्हति यदा अणुचैतन्यानां बहुलता अनन्ता भवति इति अस्माभिः इति दृश्यते। यदि सर्वे चैतन्यं सर्वे अणुचैतन्यानि इति यदि वयं समग्रचिन्तनं कुर्मः तो इति भवितुम् अर्हति। बहुलम् अस्ति, अनन्तं भवितुं शक्नोति, किन्तु इति नास्ति। तस्मात् परम् अस्ति ब्रह्म वस्तुतः इति अस्ति। न तु केवलम् अणुचैतन्यानां समग्रचिन्तनम् इति नास्ति, तस्मात् परम् अस्ति, यथा इदानीं भवती उक्तवती। अतः अणुचैतन्यानां संख्या अनन्ता भवेत्। तस्यापि अनन्तसंख्या अस्ति। सगुणब्रह्मणस्य अपि अणुचैतन्यं तदपि अनन्तसंख्या अस्ति।
अत्र प्रश्नः उदेति यत् कथं ब्रह्म सर्वेषाम् अनुचराणां बहुगुणम् अभवत्। तो इदानीम् अत्र प्रश्नः अस्ति एकः ब्रह्म कथम् अनेकं परिवर्तितं भवति, एकं चैतन्यम् एव यः पुरुषः अस्ति तत् कथं बहवः अणुचैतन्यानां परिवर्तनम् अभवत् इति प्रश्नः अस्ति। किं ब्रह्मणः पूर्वम् अणुचैतन्यानाम् अनन्तसङ्ख्या अस्ति उत ब्रह्म स्वम् अनन्तेषु भागेषु गुणयति अतः अणुचैतन्यानां बहुलमिति उच्यते। एकः ब्रह्म बहु अनेकान् अणुचैतन्यानां परिवर्तनं भवति वा तस्य बहवः विभजनं भवति इति किम् अस्ति इति प्रश्नः अस्ति। बहुलं किम् अस्ति इति प्रश्नः अस्ति। इत्युक्ते अत्र मूलप्रश्नः कः इति चेत् इत्युक्ते ब्रह्म पूर्वम् आसीत् वा अणुचैतन्यं पूर्वम् आसीत् वा इति प्रश्नः अत्र। इत्युक्ते अत्र अस्मिन् करपत्रे जगत् नाम किम् इति विषयः अस्ति। अत्र नूतनविषयः जगत् नाम किम् इति विषयः आरब्धः। तर्हि अस्माभिः उक्तं जीवात्मा कारणरहितः, पुरुषः अपि कारणरहितः इति अत्र उक्तं। तर्हि अनयोः सम्बन्धः कः? तत्र किं प्रथमम् आगतं? जीवात्मा प्रथमम् आगतः वा अथवा तत्र पुरुषः प्रथमतया आगतः वा इति प्रश्नः भवति। तदेव अत्र तस्य विषये एव इदानीं चर्चा अग्रे भवति। तर्हि पूर्वं वयं पठितवन्तः प्रतिबिम्बः इति अस्ति, साधु रिफ्लेक्षन् इन् द मनः अणुचैतन्यस्य। बहवः ये पात्राणि सन्ति, जलस्य सूर्यस्य प्रतिबिम्बः बहवः भवति, किन्तु सूर्यम् एकमेव अस्ति इति साधु इति अपि वर्णनं वयं कर्तुं शक्नुमः। सम्यक्, तथापि वर्णनं कर्तुं शक्नुमः। अत्र किम् उक्तम् इति चेत् तत्र बहुलम् इति शब्दस्य प्रयोगः कृतः अस्ति। तत्र अणुचैतन्यानां बहुलम् अस्ति ब्रह्म इति तथा उक्तम् अस्ति। तत्र प्रत्येकं मनुष्ये अणुचैतन्यं वर्तते। तर्हि अत्र अनन्तानि अणुचैतन्यानि वर्तन्ते। तेषां सर्वेषां समग्ररीत्या ब्रह्म इति वक्तुं शक्नुमः। तर्हि इदानीं प्रश्नः आयाति, एतानि अनन्त अणुचैतन्यानि पूर्वम् आसन् वा अथवा ब्रह्म पूर्वम् आसीत् वा इति अत्र प्रश्नः अस्ति। इत्युक्ते ब्रह्म एव तस्य स्वम् अणुचैतन्यरूपेण परिणतं वा अथवा प्रथमतया अणुचैतन्यानि आसन् तदनन्तरं ब्रह्म आगतं वा इति तादृशप्रश्नः अत्र अस्मिन् परिच्छेदे उद्भावितः अस्ति। तस्य उत्तरं किम् इति वयम् अग्रिमपरिच्छेदे वयं पश्यामः। तर्हि अत्र समयः अतीतः इति कृत्वा अत्र स्थगनं कुर्मः। कोऽपि प्रश्नः वा? अस्तु, नास्ति महोदय। अस्तु तर्हि महोदय, एकः प्रश्नः। अत्र पूर्वं यदा इतः पर्यन्तं पठितम् एतत् टिप्पणी नोट्स् प्रेषयितुं शक्नोति वा? किं नोट्स्? इतः पर्यन्तं यदा पठितम् इदानीं संसारविषये तत्तु अस्माकं तत्र अहम् अस्माकं वेब्सैट् मध्ये स्थापयामि, सर्वं तत्रैव स्थापयामि। लिङ्क् तत्र द्रष्टुं शक्नोति। अस्तु भगिनी, यदि ध्वनिमुद्रा तत्र योगनिष्ठं जीवनं 2 तत्र गच्छतु, पार्श्वे करपत्रमपि अस्ति, तत्र करपत्राणि सन्ति। आमां, समीचीनं। धन्यवादः महोदय। धन्यवादः। नमस्कारः। धन्यवादः भगिनी, नमस्कारः। नमस्कारः।